ब्रह्म च आयुः कीर्तिं प्रजां ददुः भागधेये नैवैनं प्रणयति ब्राह्मण आरुषेय उद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदविधि ब्राह्मणे वदन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्नाश्लीलङ्कीर्तयेदेता एव देवताः प्रीणाति पर्याप्त्या अनन्तरायाग सर्वस्तोमोतिरात्र उत्तममहद्भवति तत्त्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति। ओम पर्याप्त्या अनन्तरायाय पर्याप्त्यै पर्याप्त्या अनन्तरायाय सर्वस्तोमोऽनन्तरायाय पर्याप्त्यै पर्याप्त्या अनन्तरायाय सर्वस्तोमः पर्याप्त्या इति परि आप्त्यै तस्याग्ने भाजये हमा मोदः प्रमोद आनन्दः मुष्कयोर्निहितस्तपः श्रुत्वेव कामस्य तृप्याणि दक्षिणानां प्रतिग्रहे मुखगो हिमम शोभय भूयागो सञ्च भगं कुरु।